अतो जे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनसमुभयोराग्न्योर्जन्म जास्यते हस्तैकवः परातः ॐ पयः पृथिव्यां पय औषधीकुपयोद्व्यन्तरिक्षे पयोधाः पयस्वतीः प्रतिशः सन्तु मय्यम्म भगवते जुर्हरेश्वर महादेवाय नमो नमः पयस्नानं समर्पयामि पयस्नानान्ते शुद्धोदकजले स्नानं समर्पयामि शुद्धांगाचमनीयं जलं समर्पयामि भगवते जुर्हरेश्वर महादेवाय नमो नमः पञ्चनद्यः सरस्वतीमपि यन्ति स्रोतसः सरस्वती तु पञ्चधाशो देशे भवत्सरिता पञ्चामृतं मया नीतं पयोदधिघृतं मधु शर्करा समायुक्तं स्नानार्थं प्रतिगृहीतां भगवते श्री जुर्हरेश्वर महादेवाय नमो नमः मृत पंचामृत स्नानं समर्पयामि पंचामृत स्नानान्ते शुद्धोदक जल स्नानं समर्पयामि शुद्धांगात्मनीयं जलं समर्पयामि भगवते जुर्हरेश्वर महादेवाय नमो नमः।